शास्त्राणां परिचयात्मकः वर्गः अस्माकम् आदौ कार्यकर्तॄणां कृते भवेत्। तेन प्रेरणां प्राप्य वयमपि स्वस्वप्रान्ते शास्त्रस्य अध्ययनकर्तारः शास्त्रस्य पाठकाः अपि भवेयुः। तन्निमित्तं कश्चन परिचयात्मकः सप्ताहात्मकः वर्गः भवेत्। तस्मिन्नेव क्रमे इदानीं प्रथमतया शास्त्रपरिचयस्य वर्गः एक सप्ताहस्य न्यायशास्त्रस्य आदौ परिचयः भवेत्। अतः वयम् एकेपि आगताः प्रतिप्रान्तं द्वौ अत्र भागं स्वीकर्तुम् अर्हतः इति आदौ निर्णयः आसीत्। तदनुगुणमेव वयं प्रान्ततः विशेषेण चिताः। अतः अस्माकम् अत्र भागस्वीकरणस्य अपि एकः उद्देश्यः अस्ति। अग्रे अस्माभिः अपि शास्त्रे किञ्चित् गतिवर्धनीया, तस्मिन् परागः सुगन्धः प्राप्तव्यः। एषः वर्गः एक सप्ताहात्मकः भविष्यति। प्रतिदिनं 4वादनतः 5वादनपर्यन्तं भविष्यति। वर्गस्य अद्य प्रथमं दिनम् अस्ति। अतः अस्मासु विद्यमानाः अस्माकम् अध्यक्षाः प्रोफेसर् गोपबन्धु मिश्र महोदयाः सन्ति। तान् अहं विशेषेण प्रार्थये यत् एतस्य वर्गस्य शुभारम्भकाले शुभकामना दिशि कतिचन प्रेरणावाक्यानि उक्त्वा एतस्य कार्यक्रमस्य वर्गस्य शुभारम्भं कुर्वन्तु इति सादरम्। बान्धवाः, ज्येष्ठाः वयोज्येष्ठाः कार्यकर्तारः तथा च पदाधिकारिणः तथा च न्यायशास्त्रवित् मान्यः डॉक्टर विश्वनाथ हिताल महोदयः यः अस्मान् उपदेक्ष्यति शास्त्रं न्यायशास्त्रं, सर्वेभ्यः नमो नमः। सर्वेषां स्वागतम् अस्मिन् विशिष्टसत्रे। तेषां सर्वेषाम् अभिनन्दनम्। इदानीं यावत् यथा वयं जानीमः, मुखभाषा भूत्वा केवलं न स्यात्, हृदयस्य भाषा अस्माकं मूलभाषा, मूलचिन्तनस्य भाषा भवेत्। मूलचिन्तनं नाम यः अस्मान् उपदिशति, यः प्रसङ्गः, तदेव अस्माकं मूलम्। इदानीं मूलं किं? तदेव शास्त्रम् इति उच्यते। शास्त्रं किञ्च प्रयोगः अथवा काव्यम् इति द्विविधं कथयितुं शक्यते। महोदयाः, शास्त्रविषये महर्षिः पतञ्जलिः शास्त्राणां किं कार्यम् इति विषये शब्दप्रयोगकाले यदि शब्दाः प्रयुज्यन्ते सर्वैः जनैः अर्थम् उद्दिश्य अर्थाः अपि भवन्ति, शब्दाः अपि भवन्ति, तर्हि शास्त्रस्य किं प्रयोजनं? शास्त्रं किं कुरुते इति प्रश्नम् उत्थाप्य तेन एव उत्तरं दत्तं। लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः। लोकाः शुद्धं वा अशुद्धं वा यथा कथञ्चित् स्वस्व अर्थम् उद्दिश्य शब्दान् व्यवहरन्ति, किन्तु शास्त्रं किं वदति? एषः शब्दः साधुशब्दः प्रयोगार्हः, असाधुशब्दः प्रयोग अनर्हः इति भेदं दर्शयति। भेदे दर्शिते अपि सति जनाः तदेव वक्त्वा सर्वथा श्रेयः अथवा उत्तममेव साधुशब्दमेव व्यवहरिष्यन्ति, तथा न दृश्यते। तथापि शास्त्रं स्वकर्तव्यं पालयति। अतः तावान् एव शास्त्रस्य धर्मः, अर्थात् अस्माकं धर्मे प्रवृत्तिः प्रतिशास्त्रं प्रतिविषयम् अस्माकं धर्मे प्रवृत्तिः, अधर्मात् निवृत्तिः, औचित्ये प्रवृत्तिः, अनुचित्यात् निवृत्तिः इति एषः भेदः अस्माकं मनसि भवेत् सर्वथा। रामादिवत् प्रवर्तितव्यं, न रावणादिवत्। काव्यमपि तथैव आचरति। सद्यः परनिर्वृत्तये शिवेतरक्षते काव्यमपि तथैव आचरति। कान्तासंहितया उपदेश योगः भवतु, अथवा प्रभुसंहिता वेदवाक्यानि भवन्तु, वेदादिशास्त्राणि भवन्तु, अथवा मित्रसंहितानि पुराणादिवाक्यानि भवन्तु, सर्वत्र एकमेव उद्दिश्य सर्वे प्रवर्तमानाः सन्ति। किं नाम? रामादिवत् प्रवर्तितव्यं, न रावणादिवत्। औचित्ये प्रवृत्तिः, अनुचित्यात् निवृत्तिः। सर्वेषु प्रसंगेषु जीवने व्यावहारिकेषु अथवा सैद्धान्तिकेषु अपि प्रसंगेषु सर्वत्र औचित्ये प्रवृत्तिः, अनुचित्यात् निवृत्तिः। एककर वृत्तौ प्रवृत्तिः,
अहितकरवृत्तितः निवृत्तिः। सर्वेषां कल्याणाय यत् आनुकूल्यम् अस्ति तस्मिन् प्रवृत्तिः, सर्वेषाम् अहितकरम् अस्ति यत् तस्मात् निवृत्तिः। एतद् उद्दिश्य सर्वाणि शास्त्राणि प्रवर्तन्ते। अतः अस्माकं सर्वाणि शास्त्राणि स्वस्वप्रसङ्गे तदेव उद्दिश्य जनान् नियमयन्ति, उपदिशन्ति। एतस्मिन् प्रसङ्गे अस्माकं सर्वेषाम् अखिलभारतीय दृष्ट्या अखिलविश्वस्य कल्याणकामनायै एषा प्रवृत्तिः मौलिकप्रवृत्तिः, मूलप्रसङ्गः। अतः मूलप्रसङ्गः अस्माभिः ग्रहणीयः, स्वीकरणीयः, अभ्यसनीयः, अग्रे स्थापनीयः, अग्रे विश्वस्य सर्वेषां पुरतः दर्शनीयः अपि प्रसङ्गः अस्ति। अतः मूलम् अस्माकं शास्त्रं, केवलं भाषामात्रम् अस्माकं मूलम् इति न। अतः शास्त्ररक्षणं यावत् सम्भाषणम् आदिमं सोपानं चेत् शास्त्ररक्षणम् आजीवनं तानि सोपानानि। शास्त्रस्य अन्तिमचक्रं किमपि नास्ति, पूर्णविरामः नास्ति। शास्त्रेषु कुत्रापि शास्त्रकारैः कदापि न उक्तम् एषः पूर्णविरामः, एतदनन्तरं शास्त्रं न प्रवर्तिष्यते इति। शास्त्रं प्रवर्तमानमपि अस्ति, प्रवर्तितं प्रवर्तमानं प्रवर्तिष्यते अपि। तादृशशास्त्रस्य परम्परा सदा समारम्भा परम्परा अस्ति। शङ्कराचार्य मध्यमापि अस्ति, अस्मदाचार्यपर्यन्ता अस्ति। सर्वेषु कालेषु अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां इति वदामः। तन्नाम वयमपि वदामः अस्मदाचार्यपर्यन्ताम्। अस्माकं गुरवः आचार्याः अपि वदन्ति स्म अस्मदाचार्यपर्यन्तां, तेषामपि गुरवः वदन्ति स्म अस्मदाचार्यपर्यन्तां, तेषामपि गुरवः वदन्ति स्म। इदानीम् आधुनिक आगामिनि काले अपि अस्माकं शिष्याः अपि वदिष्यन्ति अस्मदाचार्यपर्यन्तां। तृतीयपङ्क्तौ यत् महत्त्वम् अस्ति, सदाशिवसमारम्भां शङ्कराचार्यमध्यमां, तृतीयम् अस्मदाचार्यपर्यन्ताम्। एषा पङ्क्तिः अतीव महत्त्वपूर्णा। यदि अस्माकं काले आचार्याः न स्युः, आचार्याणां मध्ये परम्परा स्यात्, तर्हि एषा पङ्क्तिः कुत्र भविष्यति? अतः संस्कृतभारती द्वारा अस्मदाचार्यपर्यन्तां गुरुपरम्परां साधयितुम् एषा विशिष्टकल्पना, विशिष्टप्रसङ्गः चिन्तितः, साध्यमानः अस्ति। तदर्थं सर्वे ये चिन्तकाः, विचारकाः एतदर्थम् उद्यमं कुर्वाणः सर्वेपि प्रशंसार्हाः। सर्वेषां धन्यवादान् विज्ञापयामि सर्वेषां कृते। एतस्मिन् पुनः न्यायशास्त्रं पदवाक्यप्रमाण इति तेषु अन्तिमं यथोत्तरं वनिनां प्रामाण्यम् इति कारणेन इति रीत्या पदवाक्यप्रमाणेषु प्रमाणपदस्य अन्तिमत्वात् प्राथम्यम् अद्य प्रारभ्यते। तन्नाम न्यायः अस्ति चेत्, मम मित्रम् एकं वदति स्म, सर्वे तु अन्यायं पठन्ति, ये न्यायं पठन्ति एव न्यायं पठन्ति, अतः ये व्याकरणं किमपि अपरं शास्त्रं पठन्ति ते अन्यायं पठन्ति, न्यायं परित्यज्य किमपि शास्त्रं नास्ति इति तस्य मतम्। अर्थात् जीवने न्यायः प्रवर्तेत, न्याये अस्माकं प्रवृत्तिः भवेत्, प्रमाणे अस्माकं ध्यानं भवेत्, प्रामाणिकं जीवनं भवेत्, प्रामाणिकं वचनं भवेत्, प्रामाणिकम् आचरणं भवेत्। तदर्थमेव न्यायशास्त्रेण एव एषः प्रसङ्गः प्रारभ्येत इति मत्वा यत् प्रारब्धं तदर्थं वर्धापनानि पुनः पुनः स्वागतं व्याहरामि। एतस्य औपचारिकम् उद्घाटनमपि विदधामि। एतस्य सङ्कल्पस्य पूर्तये श्री भगवान् साम्ब सदाशिवः सदा अस्माकं कृते अनुग्रहं कुर्यात् इति भूयो भूयः साम्ब सदाशिवं सम्प्रार्थ्य विरमामि। धन्यवादः। धन्यवादः महोदय। अग्रे अद्यतन विषय प्रवर्तकः यः महोदयः तस्य परिचयं कारयामि। डॉक्टर विश्वनाथ धीताल महोदयः। महोदयेन काश्यामेव गुरोः सकाशे बहु श्रमसाध्यं न्यायशास्त्रस्य अध्ययनं विधाय तस्मिन् शास्त्रे गभीरम् अध्ययनं कृत्वा बहूनि पुस्तकानि अपि महोदयेन लिखितानि। इदानीमपि गुरोः सकाशे उपविश्य अध्ययनं कुर्वन्ति। महोदयाः काशी हिंदू विश्वविद्यालये भारतीय प्रौद्योगिकी संस्थाने IIT मध्ये मानविकी विभागे आचार्याः सन्ति। संस्कृतभारत्याः आरम्भतः कार्यकर्तृत्वेन एक सामान्य कार्यकर्ता रूपेण संभाषण शिबिरं वर्गः विविध कार्यक्रमेषु भाग्यवहनं, तथैव इदानीम् अखिल भारतीय शलाका परीक्षायाः महोदयाः सहसंयोजकाः अपि सन्ति।
काश्यामेव वासः निरन्तरं शास्त्रपरम्परा रक्षणीया एतस्मिन् विषये चिन्तमानाः न्यायशास्त्रस्य अस्माकं कृते अत्यन्त सरलपद्धत्या यतोहि आदौ निवेदनं कृतम् आसीत् वयं सर्वे कार्यकर्तारः शास्त्रविषयिणी श्रद्धा अस्ति गौरवम् अस्ति परन्तु इदानीं तत् शास्त्रविषये अस्माकं बहु गतिः नास्ति अतः अस्माकं स्तरम् आगत्य किञ्चित् पाठयितुं प्रयत्नं कुर्वन्तु अस्माकं निवेदनपुरस्सरं तैः बहुविध उपकरणानि सज्जीकृतानि सर्वमपि सज्जीकृतम् अस्माकं पुरतः आगमिष्यति इदानीम् अहं प्रार्थये डॉक्टर विश्वनाथ धीताल महोदयं कृपया इमं वर्गम् अग्रे निर्वहतु इति डॉक्टर विश्वनाथ धीताल महोदय। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति आभाणकं सर्वप्रसिद्धं वर्तते एव। यथा संजीव महोदयेन उक्तम् अत्र प्रायः तथा जनाः सन्ति येषां विशेषतः शास्त्रेषु गतिः नास्ति जिज्ञासवः सन्ति इति रीत्या अहं प्राथमिकरूपेण एव विषयप्रवर्तनं करोमि। तर्हि प्रथमतः अत्र यतोहि न्यायशास्त्रं दर्शनशास्त्रं दर्शनेषु अन्तर्भूतमिदं शास्त्रं वर्तते। अतः कानि तत्र दर्शनशब्दस्य को अर्थः इति प्रथमं विवेचयामि। तत्पूर्वं यत् उपरि लिखितमस्ति काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् अत्र काणादं कणादेन प्रोक्तं काणादं तर्हि काणादम् इत्यनेन वैशेषिकशास्त्रम् इति आगच्छति प्रथमतः किन्तु अत्र वैशेषिकदर्शनपदेन न्यायशास्त्रस्यापि गणना करणीया भवति। तत् कथम् इति वयं पश्चात् स्वयमेव ज्ञास्यामः। पुनश्च पाणिनीयं व्याकरणं शास्त्रम् तर्हि व्याकरणशास्त्रस्य न्यायशास्त्रस्य च सर्वशास्त्रोपकारकत्वम् अस्ति। यतोहि व्याकरणशास्त्रं विना वयं पदमेव न जानीमः पदस्य व्युत्पत्तिः पदस्य रचना कथं भवति तस्य साधुत्वम् असाधुत्वं वा वयं न जानीमः। यथा इदानीमेव आचार्यैः गोपबन्धुमिश्रमहोदयैः व्याख्यातं तथैव न्यायशास्त्रम् अर्थशास्त्रं वर्तते। अर्थस्य पदार्थस्य चिन्तनं करोति। अतः यदा वयं पदं जानीमः तदनन्तरं तस्य गभीरचिन्तनार्थं पदार्थानां विवेचना यदा करणीया भवति तदा न्यायशास्त्रस्य तत्र विशेषतः उपयोगिता भविष्यति। अस्तु न्यायशास्त्रस्य वैशिष्ट्यं किम् इति पुनः अहम् अग्रे वक्ष्यामि। इदानीं सामान्यतः दर्शनविषये पूर्वं किञ्चित् उपस्थापयामि। दर्शनशब्दम् अत्र अस्ति दृश्यते अनेन इति दर्शनम्। दृश् धातुः अस्ति। दृश् धातोः अत्र करणे गय प्रत्ययः क्रियते दृश्यते अनेन इति दर्शनम्। यद्यपि दर्शनशब्दे केवलं करणव्युत्पत्तिः एव भवति इति नास्ति किन्तु अत्र दर्शनशास्त्रमिति अस्माकं विवक्षा वर्तते। तर्हि केन दृश्यते? सामान्यतः वयम् इन्द्रियद्वारा पश्यामः चक्षुरिन्द्रियेण पश्यामः चक्षुः द्वारा दृश्यते किन्तु अत्र दर्शनम् इन्द्रियजन्यं दर्शनं न ग्राह्यं। तदर्थं शास्त्रस्य अपेक्षा वस्तुतः नास्ति। इन्द्रियद्वारा येषां वस्तूनां ज्ञानं वयं कर्तुं शक्नुमः तदर्थं शास्त्रस्य आवश्यकता नास्ति। तर्हि यस्य दर्शनार्थं शास्त्रं रचितं येन शास्त्रेण किं दृश्यते? तर्हि तत्र श्रीमान् गंगेश उपाध्यायः स्वकीय चिंतामणि ग्रंथे लिखति अथ जगदेव दुःखपङ्कनिमग्नम् उद्दिदीर्षु अष्टादश विद्यास्थानेषु अभ्यर्थिततमाम् अन्वीक्षिकिं परमकारुणिको मुनि प्रणिनाय। तस्य तात्पर्यं जगदेव दुःखपङ्कनिमग्नं वर्तते। दुःखपङ्कनिमग्नं जगत् उद्दिदीर्षु महर्षि यदा पश्यति जनाः दुःखिनः सन्ति दुःखपङ्के निमग्नाः सन्ति तेषां जनानाम् उद्धारः कथं भवेत् इति दृष्ट्या शास्त्रं रचयति शास्त्रस्य निर्माणं करोति। तर्हि जगत् उद्धारः कथं भविष्यति? शास्त्रेण तत् किं कार्यं क्रियते?
तर्हि स्वयम् अग्रे वयं तस्य सूत्रस्य विवेचनं करिष्यामः। तत्त्वज्ञानात् निःश्रेयसात् गमः इति सूत्रकारः वदिष्यति। तत्त्वज्ञानं तत्र अपेक्षितम्। तत्त्वज्ञानं नाम यथार्थज्ञानं। कस्य यथार्थज्ञानं? वस्तुतः आत्मनः एव यथार्थज्ञानं, स्वात्मनः एव यथार्थज्ञानम्। अतः अत्र येन शास्त्रेण आत्मस्वरूपस्य यथार्थज्ञानं भवति तत् शास्त्रं दर्शनशास्त्रं दृश्यते। अनेन अनेन आत्मस्वरूपं दृश्यते। तत् शास्त्रं दर्शनशास्त्रम् इति सामान्यतः वयं वक्तुं शक्नुमः। तर्हि अत्र भारतीयपरम्परायां षड्दर्शनानि इति प्रसिद्धं वर्तते। तत्र न्यायदर्शनस्य प्रणेता महर्षि गौतमः। वस्तुतः न्यायदर्शने ये पदार्थाः प्रतिपादिताः सन्ति ते सर्वेपि पदार्थाः वैदिकाः पदार्थाः। एतानि दर्शनानि वैदिकदर्शनानि। कानिचन दर्शनानि वेदस्य प्रामाण्यम् अभ्युपगच्छन्ति, स्वीकुर्वन्ति। पुनश्च कानिचित् दर्शनानि वेदस्य प्रामाण्यं न स्वीकुर्वन्ति। न स्वीकुर्वन्ति नाम ये वेदस्य प्रामाण्यं स्वीकुर्वन्ति यत्र तेषां मतेन सह विरोधः न भवति, परन्तु सर्वथा वेद एव प्रमाणम् इति रीत्या ते न गच्छन्ति। अत्र प्रदर्शितानि षड्दर्शनानि तु वेदस्य प्रामाण्यं सर्वथा स्वीकुर्वन्ति। अतः अस्माकं या परंपरा या रीति वेदे सर्वम् उक्तं वर्तते। यतोहि वेदस्य ईश्वरोक्तत्वं। यद्यपि अत्रापि मतभेदः अस्ति। केचन वदन्ति वेदाः अपौरुषेयाः, नैयायिकाः वदन्ति वेदाः ईश्वरोक्ताः, ईश्वरप्रणीताः। अस्तु नाम अपौरुषेयो वा भवतु पौरुषेयो वा भवतु तत्र चिन्ता नास्ति। यतोहि पौरुषेयत्व स्वीकारेपि ईश्वर रचितत्व स्वीकरणेन तत्र दोषस्य प्रसंगः नास्ति। अतः ज्ञानानां मूलभूता वेदाः। तेषां वेदानां प्रामाण्यं एतानि दर्शनानि स्वीकुर्वन्ति। अतः इमानि दर्शनानि वैदिकदर्शनानि इति वयं वक्तुं शक्नुमः। शास्त्रे परम्परायाम् एतानि दर्शनानि आस्तिकदर्शनानि इति नाम्ना वयं जानीमः। आस्तिकदर्शनं नास्तिकदर्शनम् इति द्विधा विभागः कृतः वर्तते। अत्र आस्तिकशब्देन यः वेदस्य प्रामाण्यं स्वीकरोति स आस्तिकः इति मन्तव्यम्। प्रायः किं भवति, आस्तिकपदेन वयं स्वीकुर्मः यः ईश्वरस्य सत्तां स्वीकरोति स आस्तिकः, यः परलोकस्य सत्तां स्वीकरोति स आस्तिकः, यः पुनर्जन्मं स्वीकरोति स आस्तिकः इत्यादि वयं व्याख्यां कुर्मः। तथा व्याख्यानं यदि स्वीक्रियते तर्हि अत्र संगतं न स्यात्। यतोहि अत्र यथा पूर्वमीमांसा दर्शनमस्ति, सः तत्र पूर्वमीमांसा दर्शने ईश्वरस्य सत्ता स्वीकृता नास्ति। तथापि पूर्वमीमांसा दर्शनम् आस्तिकदर्शनम् एव अस्ति। सांख्यदर्शने भी तथा स्पष्टरूपेण ईश्वरस्य सत्ता प्रतिपादिता नास्ति। अतः अत्र आस्तिकत्वं वेदप्रामाण्य विभगन्तृत्वम् आस्तिकत्वं। वेदस्य प्रामाण्यं यः स्वीकरोति स आस्तिकः, यश्च वेदस्य प्रामाण्यं न स्वीकरोति स नास्तिकः इति व्याख्यानं वयं यदा कुर्मः। अतः आस्तिकशब्दस्य प्रयोगे नास्तिकशब्दस्य प्रयोगे कदाचित् आधुनिकव्यवहारे जनाः तथा विचिकित्सां कुर्वन्ति। यदा बौद्धाः भिक्षवः सन्ति, वयं तान् वदामः भवतां मतं नास्तिकमतं, तर्हि सः शब्दः तथा आदरणीयः नास्ति। तेपि पुनर्जन्मं स्वीकुर्वन्ति, तेपि बुद्धवचनं स्वीकुर्वन्ति, आचार्यपरम्परां स्वीकुर्वन्ति, तेपि आस्तिकाः एव स्युः। तथापि अत्र आस्तिकशब्दः नास्तिकशब्दस्य, अतः वयं तत्र कोऽपि विभेदः न भवेत्, कापि समस्या समाजे न भवेत् इति वैदिकदर्शनम् अवैदिकदर्शनम् इति विभागं कुर्मः। तर्हि यः न्यायदर्शनमस्ति, न्यायदर्शनस्य आचार्यः महर्षि गौतमः। पुनश्च वैशेषिकदर्शनस्य आचार्यः महर्षि कणादः। सांख्यदर्शनस्य आचार्यः महर्षि कपिलः। योगदर्शनस्य आचार्यः महर्षि पतञ्जलिः। पूर्वमीमांसा दर्शनस्य आचार्यः महर्षि जैमिनिः। उत्तरमीमांसा दर्शनस्य आचार्यः महर्षि वेदव्यासः। पूर्वमीमांसा दर्शनमेव
सामान्यतः मीमांसा दर्शनमिति पदेन वयं जानीमः। तर्हि तत्र मीमांसा दर्शनं यदा वयं वदामः तदा पूर्वमीमांसा दर्शनं तत्र स्वीकरणीयं। पुनश्च उत्तरमीमांसा दर्शनम् इति शब्दस्य तथा व्यवहारे प्रयोगः न भवति, तत्र वेदान्तदर्शनम् इति शब्दस्य प्रयोगः भवति। तर्हि वेदान्तदर्शनम् इति कथनेन उत्तरमीमांसा दर्शनस्य ग्रहणं करणीयम् अस्ति। अहं मन्ये एतावता एतत् स्पष्टमस्ति, अत्र कश्चन क्लेशः नास्ति। अत्र अन्यानि त्रीणि दर्शनानि अत्र प्रतिपादितानि सन्ति, चार्वाकदर्शनं, जैनदर्शनं, बौद्धदर्शनं च। एतानि दर्शनानि त्रीणि नास्तिकदर्शनानि इति कथ्यन्ते, नाम अवैदिकदर्शनानि। एतानि दर्शनानि वेदस्य प्रामाण्यं सर्वथा न स्वीकुर्वन्ति। कानिचित् यत्र तेषां रोचते तत्र स्वीकुर्वन्ति, परन्तु वेदः एव प्रमाणम् इति रीत्या ते न चलन्ति। अतः एतानि दर्शनानि नास्तिकदर्शनानि इति वयं वदामः। तर्हि अत्र वामभागे षड्दर्शनानि अस्माभिः उक्तानि वैदिकदर्शनानि, अत्र दक्षिणभागे चार्वाकदर्शनं, जैनदर्शनं, बौद्धदर्शनम् इति त्रीणि दर्शनानि सन्ति। चार्वाकदर्शनस्य आचार्यः देवगुरु बृहस्पति इति कथ्यते। जैनदर्शनस्य आचार्यः ऋषभदेवः। तत्र तीर्थङ्कराः भवन्ति, जैनदर्शनेषु आचार्येषु तीर्थङ्कराः इति उच्यन्ते। प्रथमतीर्थङ्करः ऋषभदेवः, तत्र 24 तीर्थङ्कराः भवन्ति, अन्तिमः तीर्थङ्करः महावीरः। तथैव बौद्धदर्शनं, बौद्धदर्शनस्य आचार्यः प्रणेता महर्षि तत्र गौतमबुद्धः इति वयं जानीमः एव। एतानि त्रीणि दर्शनानि वेदस्य प्रामाण्यं न स्वीकुर्वन्ति, तेषां स्वकीय आचार्याः एव तत्र प्रमाणभूताः, तेषां स्वकीय परम्परानुसारं तेषे ग्रन्थाः रचिताः सन्ति। अतः वयं सामान्यतः भारतीयदर्शनस्य यदा विभागं कुर्मः तर्हि एतानि नवदर्शनानि आगच्छन्ति। तत्र किन्तु अत्र प्रायः जनानां प्रश्नः भवति, अत्र भवितुं शक्नोति, दर्शनानि तु षट् इति प्रसिद्धं वर्तते, षड् दर्शनानि इति। तर्हि भवता अत्र नवदर्शनानि कथम् उक्तानि, अयं प्रश्नः स्यात्। तर्हि तत्र किं कुर्मः, तत्र मार्गद्वयं वर्तते। एकः मार्गः षड्दर्शनम् इति कथनेन केवलं वैदिकदर्शनानां गणना क्रियते, तर्हि षड्दर्शनं, तर्हि तत्र षड्दर्शनानि सन्ति एव। अपरः मार्गः षड्दर्शनम् इति शब्देन नवानामपि ग्रहणं वयं कर्तुं शक्नुमः। तत् कथम् इति चेत् तत्र न्यायवैशेषिकम् इति एकं दर्शनं, तत्र न्यायदर्शनस्य वैशेषिकदर्शनस्य च समानतन्त्रता अस्ति, नाम तत्र परस्परं महान् भेदः नास्ति, एकमत्यं बहुत्र अस्ति। अतः न्यायदर्शनं वैशेषिकदर्शनं च एकं न्यायवैशेषिकदर्शनं। सांख्ययोगदर्शनं, सांख्यदर्शने योगदर्शने अपि तथा महान् भेदः नास्ति, तत्र तत्र 25 तत्त्वानि पुनश्च तत्र 26 तत्त्वानि ईश्वरस्य एकः भेदः। अतः सांख्ययोगदर्शनम् इति एकं द्वितीयं, पुनश्च मीमांसादर्शनम् इति तृतीयम्। एवं रीत्या वैदिकदर्शनानि त्रीणि पुनश्च अवैदिकदर्शनानि त्रीणि इति कृत्वा षड्दर्शनम् इति पदेन वयं एतेषां सर्वेषां नवानाम् अपि दर्शनानां ग्रहणं कर्तुं शक्नुमः एव। अहं मन्ये अत्र इदानीं स्पष्टता अस्ति, सन्देहः नास्ति। तर्हि अहम् इदानीम् अग्रे गच्छामि। अहम् आगच्छामि न्यायदर्शने। तर्हि न्यायशब्दस्य व्युत्पत्तिः कथं भवति, न्यायशब्दः कथं निष्पद्यते। तर्हि नीपूर्वकात् इर् धातुः अस्य इर्गतो धातुः अस्ति, तस्य अर्थः कः इति चेत् वाचस्पतिमिश्रेण स्वकीय तात्पर्यटीकायां लिखितम् अस्ति, नीयते प्राप्यते विवक्षितार्थसिद्धिः अनेन स न्याय। येन शास्त्रेण विवक्षितस्य अर्थस्य सिद्धिर्भवति। नीयते नाम प्राप्यते, गत्यर्थका ये धातवः गतिज्ञानं गतिप्राप्ति इति अनेके अर्थाः भवन्ति। अत्र प्राप्तिः, कस्य प्राप्तिः, विवक्षितस्य अर्थस्य प्राप्तिः। तर्हि विवक्षितः अर्थः कः, तर्हि सामान्यतः वयं वक्तुं शक्नुमः विवक्षित अस्माकं सर्वेषां मनुष्याणां विवक्षितः अर्थस्तु सुखं, सर्वे सुखम् इच्छन्ति। तर्हि सुखं तु तत्त्वज्ञानेन प्राप्यते, मोक्षरूपं सुखं सर्वे इच्छन्ति। अतः विवक्षितस्य अर्थस्य मोक्षस्य
परमसुखस्य परमानन्दस्य प्राप्तिः अनेन भवति सः न्यायः इति उच्यते। तर्हि न्यायशास्त्राध्ययनेन वयं तत्त्वज्ञानं प्राप्तुं शक्नुमः, मोक्षस्य अधिगमः कर्तुं शक्यते। कथम् इति अग्रे वदिष्यामि। अथवा सामान्यतः न्यायः इति न्यायशब्दस्य न्यायशास्त्रस्य अपरं नाम भवति तर्कशास्त्रं। वयं तर्कं कुर्मः, अनुमानं कुर्मः। पर्वते धूमं दृष्ट्वा बन्नेः अनुमानं क्रियते, पर्वते धूमः अस्ति अतः बन्नी अपि अस्ति। तत्र पञ्चावयववाक्यानां प्रयोगः भवति। पर्वतो वह्निमान् धूमात्। यदि अवसरः समयः भविष्यति तर्हि अहम् अनुमानस्य विषये पश्चात् वदिष्यामि। तर्हि तत्र अनुमानक्रमे यः विवक्षितः अर्थः पर्वते बन्नी, अर्थात् अस्माकं यः साध्यः, यं वयं यस्य सिद्धिं कर्तुं वयम् इच्छामः स एव साध्यः, तस्य सिद्धिः अनेन भवति, स न्यायः इति तत्र वाचस्पतिमिश्रेण न्यायशब्दस्य व्युत्पत्त्यर्थः प्रतिपादितः वर्तते। पुनश्च यः भाष्यकारः न्यायभाष्यकारः अस्ति सः वदति प्रमाणैः अर्थपरीक्षणं न्यायः। आचार्यैः प्रथमतः एव उक्तं पदवाक्य प्रमाण इति। तत्र इदं प्रमाणशास्त्रं, न्यायशास्त्रं प्रमाणशास्त्रम्। अग्रे वयं यदा पदार्थविभागं द्रक्ष्यामः तदा न्यायशास्त्रस्य तत्र न्यायशास्त्रे 16 पदार्थाः, प्रथमः पदार्थः प्रमाणं। तर्हि प्रमाणैः अर्थपरीक्षणं न्यायः। यस्मिन् शास्त्रे तत्र अर्थपरीक्षणं प्रमाणद्वारा भवति तत्शास्त्रं न्यायशास्त्रमिति वयं जानीमः इति भाष्यकारः वदति। अत्र प्रमाणस्य अत्यन्तं महत्त्वं वर्तते, अत एव न्यायशास्त्रस्य अपरं नाम प्रमाणशास्त्रमिति। अस्य अपरं नाम अस्ति आन्वीक्षिकी। आन्वीक्षिकी इत्यपि न्यायशास्त्रस्य अपरं नाम। तत् कथं न्यायशास्त्रस्य अपरं नाम आन्वीक्षिकी? तर्हि अनु ईक्षणम् अन्वीक्ष्य, अनु पश्चात् ईक्षणं, प्रत्यक्ष अनु पश्चात्, कस्य पश्चात्? प्रत्यक्षस्य पश्चात्, प्रत्यक्षानन्तरं यस्य ईक्षणं क्रियते। यथा तच्च अनुमानम्। अनुमानं कथं भवति? वयं पर्वते धूमं दृष्ट्वा बन्नेः अनुमानं कुर्मः। तर्हि धूमस्य दर्शनम् अपेक्षितं। धूमस्य प्रत्यक्षं विना बन्नेः अनुमानं कर्तुं नैव शक्यते। तर्हि अनुमानार्थं कस्यापि साध्यस्य अनुमानार्थं हेतोः प्रत्यक्षम् अपेक्षितं। प्रत्यक्षं कदाचित् शब्दप्रमाणं वा अपेक्षितं, प्रमाणान्तरेण हेतोः ज्ञानम् अपेक्षितम्। अतः अनुमानं सर्वदैव प्रत्यक्षादीनाम् अनु पश्चात् भवति। अतः अनु पश्चात् प्रत्यक्षादि अनन्तरं यस्य ईक्षणं क्रियते तत् अन्वीक्ष्य अनुमानं तया प्रवर्तते यत् शास्त्रं, तया अनुमानेन यस्य शास्त्रस्य प्रवृत्तिर्वर्तते। न्यायशास्त्रे किमस्ति? अनुमानस्य प्राधान्यं वर्तते। तत्र एके तथा आचार्याः सन्ति, तैः कदाचित् उक्तं यथा रामायणे हनुमतः यथा महात्म्यं वर्तते, हनुमान् इत्यस्य रामायणे यथा महत्त्वं वर्तते, तथैव न्यायशास्त्रे अनुमानं, रामायणे यथा हनुमान् न्याये तथैव अनुमान् इति तथा वदन्ति स्म। अतः अनुमानस्य अत्र अत्यन्तं महत्त्वं वर्तते, यतोहि अनुमानमेव तर्कशास्त्रमस्ति। अतः तर्क इंडियन लॉजिक इत्यनेन तर्कशास्त्रम् इति पदेनापि न्यायशास्त्रस्य एव परिगणना भवति। अतः अत्र अनुमानं प्रमुखं वर्तते। यद्यपि 4 प्रमाणानि न्यायशास्त्रे स्वीकृतानि सन्ति, तथापि 4 प्रमाणेषु अनुमानस्य अत्यन्तं महत्त्वं वर्तते। अतः तया अनुमानेन प्रवर्तते यत् शास्त्रं तत् न्यायशास्त्रम्। अतः न्यायशास्त्रस्य प्रमाणशास्त्रं, तर्कशास्त्रम्, अन्वीक्षिकी इति नामान्तराणि सन्ति। इदानीं किमर्थं न्यायशास्त्रस्य कः उपयोगः, किमर्थं पठ्यते? तर्हि एकः श्लोकः कस्मिंश्चित् ग्रन्थे लिखितः प्रसिद्धः वर्तते। अहं तत् श्लोकं पठामि, भवन्तः पश्यन्तु। मोहं रुणद्धि विमलीकुरुते च बुद्धिं श्रुतेत संस्कृतपदव्यवहारशक्तिं शास्त्रान्तरा व्यसनयोग्यतया युनक्ति तर्कश्रमो न कुरुते कमिहोपकारम्। तर्कश्रमः अत्र कर्ता अस्ति, तर्कश्रम इति अस्मिन् श्लोके। इह कमिहोपकारं, कम इह उपकारं न कुरुते। चतुर्थपदे इह कम उपकारं न कुरुते, तर्कश्रमः।
तर्कशास्त्रे यदि कश्चन श्रमं करोति तर्कशास्त्रे विहितः श्रमः कम उपकारं न कुरुते। तर्हि कम न कुरुते अर्थात् सर्वं कुरुते। तर्हि सर्वं किं? तर्हि अग्रे लिखितमस्ति प्रथमे मोहं रुणद्धि। मोहं नाम अंधकारं, रुणद्धि नाशयति, अज्ञानं नाशयति। वयं यदा तत्त्वज्ञानं कुर्मः तदा अज्ञानस्य नाशः भवति। मोहं रुणद्धि। विमलीकुरुते च बुद्धिं, बुद्धिं विमलीकुरुते, बुद्धिं तीक्ष्णं करोति। यथा अस्माकं यत् पेन्सिल् भवति तस्य लेखनात् पूर्वं वयं किं कुर्मः? शार्प्नेस् द्वारा तत् शार्प् कुर्मः। तथैव अस्माकं बुद्धिः न्यायशास्त्राध्ययनेन बुद्धिः सूक्ष्मा भवति। तर्हि न्यायशास्त्राध्ययनेन या सूक्ष्मा बुद्धिः सञ्जाता सा बुद्धिः कुत्रापि प्रवेष्टुं शक्नोति। अतः बुद्धिं विमलीकुरुते। सूते च संस्कृतपदव्यवहारशक्तिं। संस्कृतपदानां व्यवहारः कथं करणीयः? वयं सावधबोधपद्धतिं पठिष्यामः यदि तथा समयः अवसरः लभ्यते चेत्। तत्र कथं शब्दानां प्रयोगः करणीयः, यथा शब्दप्रयोगकरणेन तत्र दोषाः न भवेयुः, अव्याप्ति अतिव्याप्त्यादि दोषाः न भवेयुः, तथा अस्माभिः चिन्तनं करिष्यते। अतः संस्कृतपदानां व्यवहारस्य शक्तिम् अपि सूते उत्पादयति। शास्त्रान्तरा व्यसनयोग्यतया युनक्ति। शास्त्रान्त प्रथमतः एव अस्माभिः उक्तं काणादं पाणिनीयं च सर्वशास्त्रोपकारकम्। अर्थात् सर्वशास्त्रोपकारकत्वम् अस्ति। तदेव अत्र उच्यते शास्त्रान्तराणाम् अन्यानां शास्त्राणां व्याकरण वेदान्त न्यायादीनाम् अभ्यसनयोग्यतया युनक्ति बुद्धिं। यदा यावत् न्यायशास्त्रं न पठामः तावत् अन्येषु शास्त्रेषु सम्यक् प्रवेशः नैव सम्भवति। एतत् किमर्थम् इति प्रश्नः प्रायः भवेत्। तदर्थम् अहं वदामि, तत्र किमस्ति, प्रायः दशमशताब्द्यानन्तरं यदा प्रायः द्वादशशताब्द्यां तत्त्वचिन्तामणिकारः गङ्गेश उपाध्यायः तत्त्वचिन्तामणि ग्रन्थस्य रचनां कृतवान्। ततः नव्यन्यायशास्त्रस्य परम्परा आरब्धा। नव्यन्यायशास्त्रस्य तत्त्वचिन्तामणि ग्रन्थस्य तथा प्रभावः समाजे जातः तस्मिन् काले यस्य कस्यापि शास्त्रस्य विद्वान् भवतु, वेदान्ते विद्वान् वा भवतु, व्याकरणे विद्वान् वा भवतु, अपि तु नास्तिकदर्शनेषु जैनदर्शने विद्वान् वा भवतु, यस्य कस्यापि शास्त्रस्य पंडितः विद्वान् शास्त्रं यदा लिखति स्म तदा तत्त्वचिन्तामणि ग्रन्थे नव्यन्यायदर्शने या शैली प्रतिपादन शैली स्वीकृता सा शैली सर्वैः अन्यैः दार्शनिकैः अपि स्वीकृता। अतः तस्मिन् काले येऽपि ग्रन्थाः लिखिताः यथा चित्सुखी इत्यादि वेदान्त ग्रन्थाः लिखिताः, जैन ग्रन्थाः लिखिताः, व्याकरण ग्रन्थाः लिखिताः, येऽपि शास्त्राणि यान्यपि शास्त्राणि तस्मिन् काले लिखितानि, यद्यपि पदार्थाः तेषां स्वकीयशास्त्राणामेव पदार्थाः तत्र प्रतिपादिताः सन्ति, किन्तु तत्र या शैली भाषा अस्ति दोषादिदानस्य तस्य निराकरणस्य लक्षणपरिष्कारस्य या शैली या पद्धतिः न्यायशास्त्रे प्रतिपादिता वर्णिता सा एव पद्धतिः तेषु शास्त्रेषु अपि प्रयुक्ताः सन्ति। अतः यावत् न्यायस्य या शैली, न्यायस्य या पद्धतिः, न्यायस्य या परंपरा अस्ति सा पद्धतिः यावत् न ज्ञायते तावत् तेषु शास्त्रेषु प्रवेशोऽपि सर्वथा दुष्कर एव वर्तते। न केवलं व्याकरण वेदान्त आदि शास्त्रेषु, साहित्यशास्त्रे अपि ये लक्षणग्रन्थाः सन्ति तेषु अपि न्यायशास्त्रं विना प्रवेशः दुष्कर एव वर्तते। अतः येऽपि जनाः, येऽपि जिज्ञासवः व्याकरणे वा वेदान्ते वा अन्येषु शास्त्रेषु वा गतिं प्राप्तुम् इच्छन्ति, इच्छा वर्तते येषां, तैः सर्वैः प्रथमतः न्यायशास्त्रे श्रमः करणीयः, तर्कश्रमः। तर्हि तर्कश्रमः न कुरुते कमिहोपकारं सर्वम् उपकारं कुरुते। एकवारम् अहं पुनः श्लोकं वदामि। श्लोकस्य अर्थः सर्वैः अवगतः एव स्यात् इति मन्ये। मोहं रुणद्धि विमलीकुरुते च बुद्धिं
श्रुते च संस्कृत पद व्यवहार शक्तिं शास्त्रांतरा व्यसन योग्यतया युनक्ति तर्कश्रमो न कुरुते कमिहोपकारम्। इदानीं किञ्चित् सामान्यतः न्यायदर्शनस्य परिचयं परम्परां वदामि। न्यायशब्दस्य व्युत्पत्तिः अस्माभिः प्रतिपादिता, तस्य सामान्यतः किं महत्त्वम् इति ज्ञातं। न्यायदर्शनस्य यः सूत्रमस्ति, सूत्रग्रन्थः महर्षि गौतमेन विरचितः न्यायसूत्रं। तर्हि वयं न्यायदर्शनम् इति शब्देन स एव न्यायग्रन्थः अस्माभिः ज्ञायते। महर्षि गौतमः न्यायसूत्रं रचितवान्। तर्हि गौतमस्य अनन्तरं वात्स्यायनः भाष्यं रचितवान्। सूत्रोपरि टीका लिखिता, भाष्यं, न्यायभाष्यं वात्स्यायनेन। तस्य अनन्तरं तत्र वस्तुतः किम् आसीत्, बौद्धैः सह न्यायस्य महान् कालपर्यन्तं संघर्षः तथा जातः परम्परायाम्। अतः ये विषयाः नैयायिकैः प्रतिपादिताः, तत्र बौद्धाचार्यैः अपि तत्र खण्डनाय शास्त्रार्थः तत्र जातः, शास्त्राणि रचितानि। अतः पुनः तस्य उद्धारार्थं, तस्य दोषाणां निराकरणार्थं टीका अपेक्षिता। पुनः तेषामपि खण्डनं, एवं खण्डनमण्डन परम्परा सहस्रवर्षपर्यन्तं प्रायः इयं परम्परा जाता। अतः एव इयं सुदीर्घा परम्परा वर्तते। महर्षि गौतमेन सूत्रं लिखितं, सूत्रानन्तरं तत्र वात्स्यायनेन भाष्यं लिखितं, न्यायभाष्यं। भाष्योपरि न्यायवार्तिकम् इति उद्योतकर भारद्वाजस्य, अस्य अत्र मतभेदः अस्ति, उद्योतकर नाम वा भारद्वाज वा नाम वा उपाधि वा इति। अतः वयम् उद्योतकर भारद्वाज इति वदामः। वार्तिकम् इति वार्तिकग्रन्थः लिखितः भाष्योपरि। तत्रापि पुनः खण्डनं मण्डनम् इत्यादिकं जातं, बौद्धैः तत्रापि आक्षेपः कृतः। तदनन्तरं वाचस्पतिमिश्रः, वाचस्पतिमिश्रमहोदयस्य नाम प्रायः सर्वैः श्रूयमाणः एव भवति, यतोहि सर्वेषु दर्शनेषु एतैः महोदयैः तत्र प्रामाणिकः ग्रन्थः लिखितः वर्तते। यथा तत्र तत्त्वकौमुदी अस्ति सांख्यकारिकायां, सर्वत्र सर्वेषु अयं सरदर्शनविद् अस्ति। वाचस्पतिमिश्रद्वारा न्यायवार्तिकोपरि तात्पर्य टीका। अत्र वस्तुतः अस्माभिः किं वक्तव्यं, न्यायसूत्र भाष्य वार्तिक तात्पर्य टीका इति वक्तव्यं। तत्र प्रथमम् अस्ति न्यायसूत्रं, तत्र न्यायसूत्रं भाष्यं वार्तिकं, न्यायसूत्र भाष्य वार्तिक तात्पर्य टीका। तदनन्तरं पुनः उदयनाचार्य इति एकः न्यायप्रसिद्धः आचार्यः, तेन आचार्येण परिशुद्धि इति टीका लिखिता। तर्हि न्यायसूत्र भाष्य वार्तिक तात्पर्य टीका परिशुद्धि इति तस्य सम्पूर्णं नाम भवति, परन्तु वयं परिशुद्धि अथवा न्यायपरिशुद्धि इति नाम्ना वयं जानीमः। एवं परम्परा न्यायदर्शने अस्ति। अत्र अहं विस्तरेण न गच्छामि, यतोहि अयं प्राथमिकः वर्गः इति। अत्र अहं वदामि, तत्र न्यायसूत्रकृता महर्षि गौतमेन यत् सूत्रं प्रणीतं, तर्हि प्रथमं तावत् सूत्रमस्ति इदं, प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितण्डा हेत्वावास स्थल जाति निग्रह स्थानानां तत्त्वज्ञानान् निःश्रेषाधिगमः इति महर्षि गौतमस्य आदिमं सूत्रम्। अत्र महर्षि गौतमः किं वदति, एते अत्र 16 पदार्थाः सन्ति। न्यायदर्शने 16 पदार्थाः उक्ताः। एतेषां 16 पदार्थानां तत्त्वज्ञानात्, तत्त्वज्ञानेन, यथार्थज्ञानेन, वास्तविकज्ञानेन, असन्दिग्धज्ञानेन निःश्रेयसस्य अधिगमः प्राप्तिर्भवति। निःश्रेयसस्य, तर्हि निःश्रेयसशब्देन अपवर्गः इति उच्यते। कथम् इति चेत् सः अग्रे गच्छति, अग्रे वदति। अग्रे किं वदति, अत्र यदि प्रथमसूत्रानन्तरं प्रश्नः आगतः, पदार्थानां तत्त्वज्ञानेन कथं निःश्रेयसस्य प्राप्तिर्भवति, तर्हि द्वितीयं सूत्रं लिखितवान्, दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः इति। इदं सूत्रम्। अपवर्गः इति शब्दस्य अत्र प्रयोगः कृतः वर्तते। अपवर्गः शब्दस्य को अर्थः इति प्रश्ने सामान्यतः वयं वदामः, अपवर्गः नाम निःश्रेयसं, मोक्षः, मुक्तिः इति। भारतीयदर्शनेषु इति परिचितः शब्दः, मोक्षः, मुक्तिः, अपवर्गः, निःश्रेयसं, फलप्राप्ति इति। फल नाम सः यत् फलं, यस्य फलस्य प्राप्त्यनन्तरम् अपरं नावशिष्यते, चरमफलप्राप्तिः। परन्तु अत्र अस्य अपवर्गशब्दस्य एकः अपरः मधुरः अर्थः वर्तते। वयं जानीमः, यथा अस्माकं भाषाशास्त्रे व्याकरणे वा भाषायां
वर्गाः भवन्ति कु चु टु तु पु इति तर्हि कवर्ग चवर्ग पवर्ग तर्हि पवर्गे प फ ब भ म इति पञ्च अक्षराणि आगच्छन्ति तर्हि प शब्दस्य अर्थः भवति पतनं फ इति फलाशा फलस्य आशा फलाशा ब इत्यस्य अर्थः भवति बन्धनं भ इत्यस्य अर्थः भवति भयं म इत्यस्य अर्थः भवति मरणं तर्हि पतनं फलाशा बन्धनं भयं मरणं एते पवर्गाः न विद्यते पवर्गः यत्र इति असो अपवर्गः इति केनापि उक्तं वर्तते यतो न किञ्चित् पतनं फलाशा न बन्धनं चापि भयं न मृत्युः पवर्गहीनं पदमीक्षितं वै ततो पवर्गः कथितो मुनीन्द्रैः यतो न किञ्चित् पतनं यतः पतनं नास्ति फलाशा नास्ति बन्धनं नास्ति भयं नास्ति मृत्युः अपि नास्ति तथा यत् पदम् अस्ति पवर्गहीनं पदं मुनीन्द्रैः अपवर्गः इति कथितः इति अपवर्गस्य एवं व्याख्यानं वयं यदा कुर्मः तदापि स एव परमफलरूपः अर्थः अपवर्गः निःश्रेयसमिति अर्थः आगच्छति परन्तु कथं तत् सम्भवति प्रक्रिया का तर्हि अत्र प्रक्रियां दर्शयति महर्षि गौतमः दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम् इति अत्र क्रमः अस्ति अत्र प्रथमसूत्रे सः महर्षि वदति तत्त्वज्ञानात् निःश्रेयसाधिगमः तत्त्वज्ञानेन निःश्रेयसस्य अपवर्गस्य प्राप्तिर्भवति अत्र प्रथमसूत्रे तत्त्वज्ञानात् निःश्रेयसाधिगमः इति अस्ति तर्हि किमर्थम् एतत् तत् निःश्रेयसस्य मोक्षस्य अपवर्गस्य प्राप्तिर्भवति इति प्रथमसूत्रे उक्तं कथम् अपवर्गस्य प्राप्ति तदा अस्माकं मुख्य उद्देश्यं किं यथा मया प्रारम्भे उक्तं तत्र गङ्गेश महोदयः तत्त्वचिन्तामणि ग्रन्थे आरम्भे लिखति जगदेव दुःखपङ्कनिमग्नं जगत् उद्दिदीर्षुः जगत् दुःखपङ्कनिमग्नं वर्तते तस्य उद्धारम् इच्छति ऋषिः मुनिः अतः दुःखस्य निवृत्तिः एव फलम् इति उद्देश्य मोक्षे प्राप्ते सति दुःखस्य समूलनाशः भवति अस्माकम् उद्देश्यम् अस्ति दुःखस्य नाशः किन्तु केवलं सामान्यनाशः न समूलनाशः यथा तत्र सांख्यकारिकायामपि तत् त्रिविधदुःखानाम् नैकान्तात्यन्तिको भावात् इति अस्ति एव आत्यन्तिकदुःखनिवृत्तिः अपेक्षिता वर्तते केवलं दुःखनिवृत्तिः मात्रम् अपेक्षिता नास्ति तर्हि तस्य समूलस्य दुःखस्य नाशः कथं भवेत् तर्हि दुःखस्य मूलं द्रष्टव्यं तस्य अन्वेषणं करणीयं दुःखस्य मूलं किं तर्हि अत्र महर्षि वदति दुःखस्य मूलम् अस्ति मिथ्याज्ञानम् अत्र वयं मिथ्याज्ञानपर्यन्तं गन्तव्यं मिथ्याज्ञानम् अस्ति दुःखस्य मूलं मिथ्याज्ञानं नाम किम् अनात्मनि आत्मत्वबुद्धि आत्मनि अनात्मत्वबुद्धि मुख्यमिदं बहुविधं मिथ्याज्ञानं भवति यत् अस्माकं यत् स्वरूपम् अस्ति तत् स्वरूपम् अस्माभिः ज्ञातं नास्ति शरीरादौ ममत्वबुद्धिः अस्ति आत्मनि ममत्वबुद्धि आत्मनि अहन्तबुद्धिर्नास्ति शरीरादौ अहन्तबुद्धिः अस्ति शरीरसम्बन्धिनी पत्नीपुत्रादौ ममत्वबुद्धिर्वर्तते इदमेव मिथ्याज्ञानम् अस्ति मिथ्याज्ञानेन किं भवति दोषः जायते दोषशब्दस्य अर्थः कृतः वर्तते रागद्वेषौ यदा शरीरे अहन्तबुद्धि शरीरे अहम् इति बुद्धि शरीरसम्बन्धिनी पुत्रादौ मम इति बुद्धि तदा किं भवति एते मम अन्ये परकीया इति रागः द्वेषः स्वकीयेषु रागबुद्धिः तर्हि परकीयेषु द्वेषबुद्धिः दोषः उत्पद्यते रागद्वेषः तदनन्तरं प्रवृत्तिः जायते रागद्वेषानन्तरं प्रवृत्तिः भवति प्रवृत्ति नाम कर्म वयं कर्म कुर्मः अत्र प्रवृत्तिशब्दस्य अर्थः ग्रन्थकृतया स्वीकृतः वर्तते धर्माधर्मौ अदृष्टम् इति वयं वदामः अर्थात् प्रवृत्तिः द्विविधा शुभप्रवृत्ति अशुभप्रवृत्ति मनुष्यः शुभकर्म वा करोति अशुभकर्म वा करोति यदा शुभकर्म करोति तदा तेन कर्मणा धर्मस्य उत्पत्तिर्भवति धर्म इति न्यायशास्त्रे कश्चन गुणः आत्मनि उत्पद्यते यदा शुभकर्म कश्चन करोति तदा आत्मनि धर्म इति गुणः उत्पद्यते यदि अशुभकर्म नाम वेदविहितकर्म एव शुभकर्म वेदनिषिद्धकर्म इति अशुभकर्म यदि अशुभकर्म हिंसादि करोति चेत् तर्हि तस्य आत्मनि अधर्म उत्पद्यते धर्माधर्मौ तर्हि दोषे दोषपूर्वकं रागद्वेषपूर्वकं यदि कर्म क्रियते
तदा प्रवृत्ति। अतएव भगवान् गीतायां वदति राग द्वेषं परित्यज्य निष्काम कर्म इति निष्काम कर्मण महत्त्वं वर्तते। यदा मनुष्य निष्काम कर्म करोति राग दोषो विहाय यदि कर्म करोति चेत् तेन धर्माधर्मयोः उत्पत्तिर्न भवति। इदानीं परन्तु अस्माकं तु स्थितिः सा नास्ति। अस्माकं रागद्वेषौ वर्तेते। तर्हि रागद्वेषपूर्वकं कर्म क्रियते तेन धर्माधर्मौ उत्पद्यते। यदा धर्माधर्मौ वर्तेते, धर्म अपि अस्ति, धर्माधर्मो एव अदृष्टम् इति वयं वदामः। अदृष्टं तदेव सामान्यलौकिकशब्दे भाग्यम् इति जनाः वदन्ति, अस्माकं भाग्यम् इति। तदेव वयम् अदृष्टम् इति वदामः। अदृष्ट अनुसारम् अस्माकं जन्म भवति। यथा अस्माकं पूर्वजन्मनि कृतं कर्म अस्माकं धर्माधर्मो यथा अस्माकम् अदृष्टं यथा वर्तते तदनुसारेण जन्म भवति। मनुष्यशरीरे जन्म वा पशुआदिशरीरे वा तत्र जन्म भवति अर्थात् शरीरम् अस्माभिः लब्धं। यदि शरीरम् अस्ति चेत् दुःखम् अस्ति। यतोहि शरीरं दुःखमन्दिरम्। अतः दुःखस्य मूलं किम् अस्ति? मिथ्याज्ञानम् इति प्राप्तं। तर्हि मिथ्याज्ञानस्य निवृत्तिः कथं भवति? तर्हि मिथ्याज्ञानस्य निवृत्तिः केवलं तत्त्वज्ञानद्वारा एव सम्भवति। अन्यः उपायः नास्ति। नान्यः पन्था विद्यते येनाय। तत्त्वज्ञानं विना मिथ्याज्ञानस्य निवृत्तिः न सम्भवति। यदा शास्त्राध्ययनेन तत्त्वज्ञानं जायते तदनन्तरं मिथ्याज्ञानस्य निवृत्तिर्भवति। मिथ्याज्ञाननिवृत्तौ च दोषस्य निवृत्तिर्भवति। मिथ्याज्ञाननिवृत्तौ तत्र रागद्वेषौ नश्यतः, दोषः न भवति। दोषनाशे सति दोषपूर्वकं कर्म न भवति। प्रवृत्ति नाम धर्माधर्मौ न भवतः। यदा अदृष्टं नास्ति तदा जन्म न भवति। यदा जन्म नास्ति तदा दुःखमपि नास्ति। एवं रीत्या दुःखस्य समूलोच्छेदः अपवर्गः निःश्रेयसमेव न्यायशास्त्रस्य परमं प्रयोजनम् इति महर्षिणा गौतमेन प्रतिपादितं वर्तते। अहं मन्ये अस्माकं यः गणः इदानीम् अत्र सम्मिलितः सर्वेषामपि एषः अभीप्सितः विषयः अस्ति। अतः वयं सानन्दम् एतां न्यायशास्त्रस्य यात्रां करिष्यामः। विश्वनाथ दीताल महोदयः इतोपि चिन्तनपुरस्सरं श्वः आगमिष्यन्ति। शान्तिमन्त्रम् उक्त्वा श्वः साक्षात् 4 वयम् आरम्भं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।